याभ्यां विना न पश्यन्ति सिद्धाः त्वां पश्यन्ति। भवानी शंकरौ वन्दे श्रद्धा विश्वासरूपिणौ याभ्यां विना न पश्यन्ति सिद्धाः स्वान्तस्समीश्वरम्। अद्य श्लोकः अस्ति यस्मिन् महाकवि कालिदासः दिलीपस्य विशेषतां वदति। पूर्वस्मिन् श्लोके महाकवि कालिदासः दिलीपस्य केन वंशेन सह सम्बन्धः वर्तते तद् विषये एव निगदितवान्। सम्प्रति कालिदासः कीदृशः अस्ति दिलीपः इति विषये इदानीं वक्ति अस्मिन् श्लोके। व्यूढोरस्को वृषस्कन्धः शालप्रांशुर्महाभुजः। व्यूढो रस्को वृषस्कन्धः शालप्रांशुर्महाभुजः। आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः। क्षात्रो धर्म इवाश्रितः। व्यूढोरस्को वृषस्कन्धः शालप्रांशुर्महाभुजः। आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः। क्षात्रो धर्म इवाश्रितः। पश्यन्तु अत्र कानि संनियुक्तपदानि सन्ति, पुनः तेषाम् अवलोकनं कुर्मः। व्यूढोरस्को अत्र सन्धिः वर्तते। कः सन्धिः अस्ति इति ज्ञायते भवद्भिः पूर्वेषु अपि श्लोकेषु एषः सन्धिः दृष्टः माननीयो मनीषिणाम्। अत्र सर्वत्रैव प्रायः एव तत्र एषः सन्धिः भवद्भिः सर्वैः दृष्टः। अत्रापि एषः सन्धिः वर्तते। व्यूढोरस्को वृषस्कन्धः। अत्र यदा वयं प्रथमं कुर्मः तथा व्यूढोरस्कः वृषस्कन्धः। विसर्गसन्धि हसि च इति सूत्रेण रु रोः उकारादिदेशे गुणे तत्र दृढो व्यूढोरस्को भवति। पृथक् कुर्मः व्यूढोरस्कः। पुनश्च शालप्रांशुर्महाभुजः। यदा पृथक् कुर्मः तदा शालप्रांशुः महाभुजः इति शालप्रांशुर्महाभुजः विसर्गसन्धि। सकारस्य रेफादिकारे कृते सत्येव शालप्रांशुर्महाभुजः। शालप्रांशुः महाभुजः इति शालप्रांशुर्महाभुजः। पुनश्च अत्र पश्यन्तु क्षात्रो धर्म इत्यनयोः पदयोः यः सन्धिः व्यूढोरस्को वृषस्कन्धः इति पदयोः वर्तते सा एव सन्धिः अस्मिन् एतयोः द्वयोः पदयोः अस्ति। छात्रो धर्मः छात्रः धर्मः छात्रधर्मः हस्य इति सूत्रस्य प्रवृत्तिः अत्र भवति। पुनश्च धर्म इवाश्रितः। अत्र धर्म इवाश्रितः इत्यस्मिन् पदेपि सन्धि वर्तते। विसर्गसन्धि अस्ति। विसर्गस्य लोपः सञ्जातः। धर्मः इव इति धर्म इव। धर्मः इव इति धर्म इव। पुनश्च अत्र पश्यन्तु इवाश्रितः इवाश्रितः इत्यस्मिन् पदेपि कः सन्धि वर्तते पश्यन्तु। इव आश्रितः इव आश्रितः इवाश्रितः अकः सवर्णे दीर्घः इति दीर्घ सन्धि वर्तते। इवाश्रितः इव आश्रितः इवाश्रितः। पश्यन्तु अत्र वयं सन्धियुक्ते पदानि वयं दृष्टवन्तः। सम्प्रति वयम् अन्वयं कुर्मः। अत्र सन्ति सर्वाणि पदानि विशेषणरूपेण राज्यः दिलीपस्य
विशेषण रूपेण एव सर्वाणि पदानि सन्ति। स राजा दिलीपः कथं भूतः आसीत्, तस्य कियान् प्रभावः समाजे आसीत् इति विषये इदानीं निगदति कालिदासः। अतः अत्र यानि पदानि प्रयुक्तानि सन्ति तानि सर्वाणि एव विशेषणत्वेन प्रयुक्तानि वर्तन्ते। पश्यन्तु, व्यूढोरस्कः, अत्र व्यूढोरस्कः, वृषस्कन्धः, सालप्रांशुः, महाभुजः, आत्मकर्मक्षमं देहम् आश्रितः छात्रधर्म इव दिलीपः आसीत्। एवम् अन्वयः अस्माभिः करिष्यते। अत्र पुनः पश्यन्तु, राज्यः दिलीपस्य एव तत्र सन्ति। तत्र विशेषणानि पश्यन्तु, व्यूढोरस्कः, अत्र प्रथमाविभक्तौ एकवचने अस्ति एतत् पदम्। अतः दिलीपः इति पदस्य अत्र प्रयोगः कालिदासेन न कृतः। दिलीप इति पदस्य प्रयोगः पूर्वस्मिन् श्लोके कृतः, अस्मिन् श्लोके न कृतः। अतः यदा वयम् अन्वयं कुर्मः तदा दिलीप इति पदस्य आनयनं पूर्वस्मात् श्लोकात् करिष्यते। अतः पश्यन्तु, अत्र वयं व्यूढोरस्कः प्रथमं पदं, पुनश्च वृषस्कन्धः। अत्र पश्यन्तु, अतीव सारल्यम् अनुभवन्ति भवन्तः सर्वे एतस्य अन्वयस्य करणे। पश्यन्तु, पदानाम् इतस्ततः करणीयं नैव वर्तते। अत्र यथा यथा श्लोके पदानि आगतानि सन्ति तथा एव अस्माभिः अत्र निस्तव्यानि, तत्रैव अस्माभिः स्थापितव्यानि। यथा पश्यन्तु, व्यूढोरस्कः, यथा अत्र प्रथमं पदं वर्तते अतः तथा एव अस्माभिः स्थापितव्यं। व्यूढोरस्कः, पुनश्च वृषस्कन्धः, शालप्रांशुः, महाभुजः, पुनश्च आत्मकर्मक्षमं देहम् आश्रितः। अत्र कर्म पदं वर्तते, आश्रितः इति पदस्य कर्म पदं वर्तते किम्? आत्मकर्मक्षमं देहम्। आत्मकर्मक्षमं देहम् इति पदम् आश्रितः इति पदस्य कर्मरूपेण विद्यते। तो आत्मकर्मक्षमं देहम् आश्रितः, पुनश्च कथं भूतः? छात्रः धर्मः इव दिलीपः आसीत्। आसीत् एतस्य क्रियायाः किम् अस्माभिः आनयनं करणीयं, समायोजनं करणीयं। तो व्यूढोरस्कः कः? दिलीपः। वृषस्कन्धः कः? दिलीपः। सालप्रांशुः कः? दिलीपः। महाभुजः कः? दिलीपः। आत्मकर्मक्षमं देहम् आश्रितः कः? दिलीपः। छात्रः धर्मः इव कः? दिलीपः आसीत्। अतः अत्र सर्वाणि एव पदानि तत्र विशेषणरूपेण अत्र समागतानि सन्ति। केवलम् कर्मक्षमं देहम् इति पदम् आश्रितः इति पदस्य कर्म वर्तते। एवं सर्वाणि अत्र छात्रो धर्म इवाश्रितः इति पदम् इति वाक्यांशेन उपमीयते दिलीपः। कालिदासेन दिलीपः उपमीयते छात्रो धर्म इवाश्रितः इति वाक्यांशेन। अतः इव इति शब्दस्य प्रयोगेन अत्र किम् उपमा अलङ्कारः इदानीम् अस्माभिः दृश्यते। अत्र पश्यन्तु, तो अब इदानीम् एतस्य श्लोकस्य पश्यन्तु, बृहद्वाक्यं न उक्तवान् कालिदासः, केवलं विशेषणरूपेणैव तस्य दिलीपस्य यानि पदानि प्रयुक्तानि कालिदासेन तानि एव पर्याप्तानि वर्तन्ते। अतः पश्यन्तु, पुनश्च अत्र समासस्य स्थितिः तत्र भूयान् वर्तते, भूयसी अस्ति। व्यूढोरस्को
अत्र व्यूढो रस्कः इत्र इति समस्तपदं, वृषस्कन्ध इति समस्तपदं, सालप्रांशु इति समस्तपदं, महाभुजः इति समस्तपदं, आत्मकर्मक्षमम् इति समस्तपदम्। अत्र समस्तपदानि सन्ति। एतानि सर्वाणि समस्तपदानि सन्ति। समस्तपदानि कानि कानि सन्ति? अत्र चिन्वन्तु भवन्तः, परिचिन्वन्तु कानि सन्ति। प्रथमं पदं व्यूढो रस्कः, द्वितीयं पदं वृषस्कन्धः, तृतीयं पदं शालप्रांशुः, चतुर्थं पदं वर्तते महाभुजः, पुनश्च पञ्चमं तत्र वर्तते पदम् आत्मकर्मक्षमम् इति पञ्चपदानि सन्ति। पञ्चपदानि सन्ति समस्तानि। अत्र कः कः समासः वर्तते? पुनश्च समस्तपदानां विग्रहः कः भविष्यति? इदानीं वयं द्रक्ष्यामः। व्यूढो रस्कः इत्यस्य विग्रहं वयं कुर्मः। यदा तदा भवति व्यूढम् उरः यस्य सः व्यूढो रस्कः। व्यूढम् उरः यस्य सः व्यूढो रस्कः। अत्र बहुव्रीहिः समासः वर्तते। व्यूढ उपपद व्यूढ उर इत्यनयोः समासः। पुनश्च तत्र उरः प्रभृतिभ्यः कप् इति सूत्रेण कप् प्रत्ययः भवति यदा, तो व्यूढो रस्कः, व्यूढः उरः इति व्यूढः व्यूढम् उरः यस्य सः। उरः इति पदस्य प्रयोगः सकारात् नपुंसकलिङ्गं वर्तते। उरः इत्यस्य प्रातिपदिकं भवति उरस्। परिचयः हलन्त सकारात् नपुंसकलिङ्ग शब्दः उरः उरसि उरांसि। अत्र उरः भवति, प्रथमा विभक्तौ एकवचने उरः भवति, परन्तु नपुंसकलिङ्गे अस्ति एषः शब्दः। अतः यदा वयं विग्रहं कुर्मः व्यूढम् उरः यस्य, यदा समासः क्रियते तदा कप् प्रत्ययः आगच्छति। कः ककारः अवशिष्टः भवति। पकारस्य संज्ञा लोपे तत्र का इति अवशिष्टः, अतः व्यूढ उर इत्यनयोः शब्दयोः सन्धि भवति, गुणसन्धि। तो व्यूढ उर व्यूढोर, सकारस्य लोपः न भवति। का साक्षात् यदा आगच्छति तो व्यूढो रस्कः इति सम्पद्यते। तत्र व्यूढो रस्कः, तस्य विग्रहं वयं कथं कृतवन्तः? व्यूढम् उरः यस्य सः व्यूढो रस्कः। कः समासः? बहुव्रीहि समासः। किं लक्षणं बहुव्रीहेः? प्रायेण अन्यपदार्थप्रधानो बहुव्रीहिः। अत्र अन्यपदार्थप्रधानः वर्तते दिलीपः, एतदर्थम् अत्र बहुव्रीहि समासः वर्तते। पुनश्च वृषस्कन्धः, वृषस्कन्धः पश्यन्तु। वृषस्कन्धः इत्यस्य अत्र यदा वयं किं कुर्मः? अत्र यदा वयं विग्रहं कुर्मः तदा कथम् अस्माभिः लभ्यते? वृष इव स्कन्धौ यस्य, वृष इव अर्थात वृषस्य, क्षम्यतां, वृषस्य स्कन्धौ इव स्कन्धौ यस्य सः वृषस्कन्धः। परन्तु वृषस्य तु एकमेव स्कन्धः भवति, वृषस्य एकः स्कन्धः भवति, वृषस्य द्वौ स्कन्धौ न भवतः। द्वौ स्कन्धौ तु मनुष्यस्य भवतः। अतः यदा वयं तत्र कुर्मः वृषस्य स्कन्धः इव, या वृषस्य इव स्कन्धौ यस्य, वृषस्य इव स्कन्धौ यस्य सः वृषस्कन्धः। अत्र वृषस्कन्धः इत्यत्र कः समासः वर्तते? बहुव्रीहि समासः वर्तते। बहुव्रीहि समासः अत्रापि अस्ति।
पश्यन्तु आशयः वृष के समान स्कंध हैं जिनके कंधे हैं जिनके वृष के समान मजबूत और शक्तिशाली स्कंध कंधे हैं जिनके उनको हम वृषस्कंध कहते हैं। तो वृषस्कंध इत्यस्य आशयः वर्तते। अत्र पश्यन्तु शालप्रांशु अत्र समान कर्मधारे कर्मधारे समासः वर्तते। यदा वयं विग्रहं कुर्मः तथा कथं भूतः विग्रहः भविष्यति। शाल इव प्रांशुः, शालः इव प्रांशुः इति शालप्रांशुः, शालः इव प्रांशुः इति शालप्रांशुः। अत्र वर्तते उपमानी सामान्य वचनैः इति सूत्रेण तत्र उपमा पूर्वपद कर्मधारे, उपमा पूर्वपद कर्मधारे। यथा केन सह उपमीयते, सालेन सह उपमीयते। शालः वृक्षः, एकः वृक्षः भवति सालः, तस्य किं भवति, अतीव उन्नतः वृक्षः भवति। अतः शालवृक्षेण सह उपमीयते कालिदासः। अतः पूर्वपदम् उपमापदं वर्तते। अतः शाल इव प्रांशुः, शाल इव प्रांशुः, अत्र उपमा उपपद कर्मधारे समासः अस्ति। पश्यन्तु, इदानीं वयं पश्यामः शालप्रांशु, प्रांशु इत्यस्य अर्थ उन्नतः, उन्नतः इत्यस्य आशयः। तो शाल इव प्रांशुः, शालप्रांशुः। महाभुजः इत्यत्रापि कः समासः अस्ति, बहुव्रीहि समासः वर्तते। कथं विग्रहं कुर्मः, महान्तौ भुजौ यस्य सः, महान्तौ भुजौ यस्य सः इति महाभुजः, महान्तौ भुजौ यस्य सः इति महाभुजः। अत्र बहुव्रीहि समासः वर्तते। पुनश्च आत्मकर्मक्षमं देहम् इत्यत्र कः समासः, पश्यन्तु, आत्मकर्मक्षमं देहम्। आत्मनः कर्म इति आत्मकर्म, अत्र षष्ठी तत्पुरुष समासः। आत्मनः कर्म इति आत्मकर्म, तस्मिन् क्षमः इति आत्मकर्म क्षमः। प्रथमं तावत् तु आत्मकर्म इत्यनयोः पदयोः षष्ठी तत्पुरुष समासः, पुनश्च आत्मकर्म क्षम, पुनश्च क्षम इत्यनयोः पदयोः अपि सप्तमी तत्पुरुष समासः भविष्यति। यथा वयं विग्रहं कुर्मः तथा पश्यन्तु, आत्मनः कर्म इति आत्मकर्म षष्ठी तत्पुरुष समासः, पुनश्च आत्मकर्मणि क्षमः इति आत्मकर्म क्षमः, अत्र सप्तमी तत्पुरुष समासः। पुनश्च अत्र सप्तमी तत्पुरुष समासः वर्तते। पुनश्च एतानि सन्ति समस्त पदानि। अत्र वयं सामान्येनैव किं कुर्मः, अत्र समागतानाम् अत्र सर्वेषां पदानां वयं किं कुर्मः, परिचयं स्वीकुर्मः। व्यूढोरस्कः इत्यत्र परिचयः का, प्रातिपदिकं किं, व्यूढोरस्क, अजन्त आकारान् पुल्लिंग शब्दः वर्तते। एतस्य रूपाणि रामवत् चलन्ति। रामः, रामो, रामाः, व्यूढोरस्कः, व्यूढोरस्को, व्यूढोरस्काः। पुनश्च वृषस्कन्धः, वृषस्कन्धः एषः, एतत् पदम्, एतस्य पदस्य प्रातिपदिकं किं, वृषस्कन्ध। एतस्यापि रूपाणि, प्रातिपदिकं किं, वृषस्कन्ध, परिचयः, अजन्तकारान् पुल्लिंग शब्दः, तस्य रूपाणि अपि रामवत् चलन्ति। सालप्रांशुः महाभुजः, सालप्रांशुः महाभुजः, सालप्रांशुः इत्यस्य कः परिचयः, शालप्रांशुः इत्यस्य परिचयः वर्तते, इत्यस्य परिचयः वर्तते कः, अत्र प्रातिपदिकं किं, शालप्रांशुः, परिचयः कः,
अजंत उकारांत, अजंत उकारांत पुल्लिंग शब्दः, अजंत उकारांत पुल्लिंग शब्दः वर्तते, तस्य रूपाणि एतस्य रूपाणि गुरुवत् चलन्ति। यदा गुरोः रूपाणि चलन्ति तथा एव प्रांशु शब्दस्य रूपाणि चलन्ति। शालप्रांशुः शालप्रांशुः शालप्रांशवः, शालप्रांशुं शालप्रांशुः शालप्रांशून् शालप्रांशुना एवं रूपाणि चलन्ति। पुनश्च महाभुजः, महाभुजः इत्यस्य कः परिचयः? महाभुजः इत्यस्य कः परिचयः वर्तते? प्रातिपदिकं किमस्ति? प्रातिपदिकं वर्तते महाभुज, महाभुज इति प्रातिपदिकम् अस्ति। कः परिचयः एतस्य? अकारान्त अजन्त अकारान्त पुल्लिङ्ग शब्दः वर्तते। एतस्य रूपाणि अपि रामवत् चलन्ति। महाभुजः महाभुजौ महाभुजाः, महाभुजं महाभुजौ महाभुजान्, महाभुजेन महाभुजाभ्यां महाभुजैः एवं रूपाणि चलन्ति। आत्मकर्मक्षमम्, अत्र कः परिचयः एतस्य? अत्र तो व्यूढोरस्कः इति प्रथमा विभक्तौ वर्तते, वृषस्कन्धः इति प्रथमा विभक्तौ अस्ति, सालप्रांशु इति प्रथमा विभक्तौ वर्तते, महाभुजः इत्यपि पदम् इति पदं प्रथमा विभक्तौ वर्तते एकवचने। आत्मकर्मक्षमम्, आत्मकर्मक्षमम् इति पदं तत् प्रातिपदिकं किम्? प्रातिपदिकम् अस्ति आत्मकर्मक्षम। पुनश्च परिचयः कः? अजन्त आकारान्त पुल्लिंग शब्दः, अजन्त आकारान्त पुल्लिंग शब्दः। एतस्य रूपाणि अपि रामवत् चलन्ति, रामवत् चलन्ति। अत्र द्वितीया विभक्तौ एकवचनस्य रूपं वर्तते आत्मकर्मक्षमम्। देहं, देहम् इत्यस्य कः परिचयः? देहम् इत्यस्य प्रातिपदिकं देह, देह प्रातिपदिकं, परिचयः कः? अजन्त आकारान् पुल्लिंग शब्दः वर्तते, तस्य द्वितीया विभक्तौ एकवचने भवति देहम्। पुनश्च छात्रो धर्मः, छात्रः धर्मः, छात्रः इति पदस्य परिचयः कः? इति पदस्य परिचयः वर्तते अजन्त आकारान्त पुल्लिंग शब्दः वर्तते। एतस्य रूपाणि कथं चलन्ति? छात्रः छात्रौ छात्राः, छात्रं छात्रौ छात्राः। अत्र प्रथमा विभक्तौ एकवचने वर्तते छात्रः। धर्मः, धर्मः इति पदस्य कः परिचयः? धर्मः इति प्रातिपदिकं धर्म, अजन्त आकारान् पुल्लिंग शब्दः, एतस्य रूपाणि रामवत् चलन्ति। अत्र धर्मः इत्यस्मिन् पदे प्रथमा विभक्तौ एकवचनमस्ति। पुनश्च आश्रितः, आश्रितः इत्यस्य कः परिचयः? आश्रितः इत्यस्य परिचयः वर्तते अत्र अजन्त आकारान् पुल्लिंग शब्दः वर्तते, एतस्य रूपाणि रामवत् चलन्ति। पुनश्च अत्र प्रथमा विभक्तौ एकवचनस्य रूपं वर्तते आश्रितः। इदानीं वयं विशेषण विशेष भाव संबंधं चिन्तयामः। इदानीं पदानां परिचये यदा मया उक्तं यत् प्रातिपदिकं किमर्थम् अहं प्रातिपदिकं वदामि? प्रातिपदिकम् एतदर्थं वदामि, विभक्तियुक्तपदस्य यद् मूलपदं भवति, मूलशब्दः भवति, तस्य ज्ञानं यदि भवति चेत् तर्हि वयं सर्वेषां रूपाणां ज्ञानं कर्तुं समर्थाः भवामः। अतः प्रातिपदिकं मूलशब्दस्य ज्ञानं भवेत्। मूलशब्दस्य यदा ज्ञानं भवति तथा एव अन्यशब्देन सह तस्य सम्बन्धं कृत्वा किं कुर्मः? तस्य रूपाणि चालयामः। यथा महाभुज, व्यूढोरस्क, रसस्कन्ध, सालप्रांशु, महाभुजा, एतेषां समेषां पदानाम् अहं प्रातिपदिकम् एतदर्थम् उक्तवान्। यदि प्रातिपदिकं जानन्ति चेत् तर्हि निश्चयेनैव तस्य रूपाणि कथं चलन्ति, केन कथं चलन्ति, केन सह चलन्ति,
एवमेव यदा वयं जानीमः तदा एव रूपाणि वयं चालयितुं शक्नुमः। नो चेत् यदि प्रातिपदिकस्य ज्ञानं नास्ति तो तर्हि वयं तस्य रूपस्य ज्ञानं सम्यक् रूपेण कर्तुं न शक्नुमः। अतः प्रातिपदिकस्य ज्ञानम् आवश्यकम्। एतदर्थम् अहं यदा परिचयं करोमि, समेषां परिचयं ददामि, तदा एव अहं प्रातिपदिकं वदामि। प्रातिपदिकस्य ज्ञानम् अतीव आवश्यकं वर्तते। पुनश्च अत्र पश्यन्तु, विशेषण-विशेषभावसम्बन्धे यदा अहम् उक्तवान् आश्रितः, अत्र पुल्लिङ्गे आत्मकर्मक्षमम् इति पुल्लिङ्गे, पुनश्च छात्रा इति पुल्लिङ्गे, व्यूढो रस्कः इति पुल्लिङ्गे। कथम् अहं पुल्लिङ्गे पुल्लिङ्गे एवं कथयामि वारं वारम्? अत्र एते विशेषणानि सन्ति, दिलीपस्य विशेषणपदानि सन्ति। दिलीपस्य स्थितिः का अस्ति तथा तथानुकूलत्वेन एतेषां पदानां प्रयोगः अभूत्। दिलीपः प्रथमा विभक्तौ एकवचने अस्ति। दिलीपस्य दिलीपे पुल्लिङ्गं वर्तते। अत्र दिलीप अकारान्त पुल्लिङ्ग शब्दः अस्ति, अजन्त अकारान्त पुल्लिङ्ग शब्दः वर्तते। पुनश्च अत्र प्रथमा विभक्तौ अस्ति, अतः प्रथमा विभक्तौ पुल्लिङ्गे एवं पुल्लिङ्गे प्रथमा विभक्तौ एकवचने एव एतानि सर्वाणि पदानि सन्ति। अतः तम् आधारीकृत्य एव लिङ्गस्य निर्धारणं मया अत्र कृतमस्ति। अत्र दिलीपः पृथक् स्यात्। यदि दिलीपः पृथक् स्यात्, यदि वयं कुर्मः गुरुः, गुरुः अस्माकं गुरुः, यस्माकं नेता, अत्र अया कस्याचित् स्त्रियः या केषाञ्चित् स्त्रीणां या कस्यचित् कलत्रस्य यदि एतानि विशेषणानि भवेयुः चेत् तर्हि रूपं भिन्नं भविष्यति। इसे चिन्तयतु, केवलं कल्पनां कुर्वन्तु। यदि भवेत् सुदक्षिणा, चिन्तयतु सुदक्षिणा भवेत्, अत्र सुदक्षिणा, तो सुदक्षिणायाः कृते व्यूढो रस्का वृषस्कन्धा सालप्रांशुः महाभुजा आत्मकर्मक्षमं देहम् आश्रिता छात्रः छात्रा एवं स्त्रीलिङ्गे एव एतानि सर्वाणि परिवर्तितानि भविष्यन्ति, स्त्रीलिङ्गे परिवर्तितानि भविष्यन्ति। परन्तु यस्मिन् पदे यद् विशेषता भवति तद् विशेषतां स्वीकृत्य वर्णनं करोति कविः। अत्र दिलीपे यद् विशेषणानि यद् विशेषतां तत्र दृष्टवान् कालिदासः, तथा एव कालिदासः वर्णयति अत्र। परन्तु शब्ददृष्ट्या अहम् इदानीं वच्मि यत् कुत्रापि विशेषस्य स्वरूपं यदा वयं पश्यामः तथा एव रूपाणि वयं तथा एव विशेषणानि भवन्ति। तेषामपि निर्धारणं विशेष्यवत् एव कुर्मः, यथा अद्य अहं कृतवान्। यथा पश्यन्तु, व्यूढो रस्कः अत्र दिलीपस्य विशेषणं, रसस्कन्धः दिलीपस्य विशेषणं, सालप्रांशुः तत्र विशेषणं, तस्य महाभुजा इति विशेषणम्, आत्मकर्मक्षमम् इति कस्य विशेषणम्? आत्मकर्मक्षमम् इति कस्य विशेषणं वदन्तु भो, कः वक्तुं शक्नोति? देह। हाँ, देह इति पदस्य बहु सम्यक्। किं नाम? वैष्णवी। वैष्णवी, उत्तमा, उत्तमं वर्तते। आत्मकर्मक्षमम् इति पदस्य कस्य विशेषणं? देहस्य विशेषणम्। अथा पश्यन्तु, समानलिङ्ग समानवचन समानविभक्ति, विभक्त्यनुकूलं कूलता वर्तते अत्र कर्मक्षमं देह इति पदस्य पदेऽस्मिन् का विभक्ति वर्तते? द्वितीया विभक्ति वर्तते, एकवचनम् अस्ति। अतः आत्मकर्मक्षमं देहक्षमम् इत्यस्मिन् पदे अपि द्वितीया विभक्तिः एकवचनं वर्तते। देह इति पुल्लिङ्गे अस्ति, क्षमम् इति पुल्लिङ्गे अस्ति। क्षम इति पुल्लिङ्गे, देह पुल्लिङ्गे, क्षम पुल्लिङ्गे। अतः लिङ्गदृष्ट्या विभक्तिदृष्ट्या
पुनश्च वचन दृष्ट्या एव समानता अत्र वर्तते। तो आत्मकर्मक्षमम् इति पदं देहस्य विशेषणम्, अतः देहस्य विशेषणत्वेन एव यथा देहं यस्मिन् स्थितौ यस्यां स्थितौ देहं इति पदं भविष्यति, तथा तस्यामेव स्थितौ तस्य विशेषणमपि भविष्यति। एवम् आशयः अस्ति। छात्रः, छात्रः इति कस्य विशेषणम्? छात्रः इति कस्य विशेषणम् वदन्तु। हरि ओम्। छात्रः इति कस्य विशेषणं कश्चित् वक्तुं शक्नोति वा? भवत्सु छात्रः धर्मस्य विशेषणम्। कथं भवति छात्रः? पश्यन्तु, क्षत्रस्य अयम् इति छात्रः। छात्रः कः? धर्मः। क्षत्रिय का धर्म। तो अत्र छत्रस्य अयम् इत्यर्थे अत्र तस्येदम् इति सूत्रेण अण् प्रत्ययः भवति। यदि छात्रं शौर्यं, छात्रः धर्मः, छात्रं शौर्यं, छात्रा उदारता एवं भविष्यति। यदि छात्र धर्मस्य यदा वयं प्रयोगं कुर्मः तदा यथा विशेष्यं समागमिष्यति तथा एव विशेषणमपि भविष्यति। यदा सम्प्रति चिन्तयतु, अत्र यदि उदारता आगच्छेत् तर्हि छात्रा उदारता इव। यदि यत्र आगच्छेत् शौर्यं, छात्रं शौर्यं। यदि धर्मः आगतः, छात्रः धर्मः। अत्र विशेषणत्वेन समागतः। अतः यथा विशेष्यं समागमिष्यति तथा एव अत्र विशेषणपदानि अपि समागमिष्यन्ति। अतः छात्र इति धर्मस्य विशेषणम्। अत्र छत्रस्य अयम् इति छात्रः। अत्र तस्येदम् इति सूत्रेण तद्धित प्रत्यये तत्र अण् प्रत्ययः भवति। तत्र छात्रः, छत्रस्य अयं छात्रः। कः छात्रः? धर्मः। अतः एवम् अस्माभिः अत्र वक्ष्यते। इदानीं पश्यतु, तत्र धर्म इव आश्रितः। अत्र आसीत् पदं पश्यतु। आश्रितमपि तत्र वर्तते। कः धातु? तत्र आम् उपसर्गपूर्वकात् श्रीय धातु वर्तते। आम् उपसर्गपूर्वकात् श्रीय धातु ता प्रत्ययः भवति। अत्र कर्तरि प्रत्ययः वर्तते। ता प्रत्ययः क्वचित् अहं पूर्वं तत्र पाठितवान् अस्मि। ता प्रत्ययस्य प्रयोगः कर्मणि, कर्तरि, भावे च इति तत्र त्रिषु भवति। आश्रितः आम् उपसर्गपूर्वकात् श्रीय धातोः ता प्रत्ययः भवति। कर्तरि अस्ति, अतः यदा कर्तरि भवति अतः एतस्य अपि रूपाणि चलन्ति। अर्थात् यदा एतत् पदं यदि कस्याचित् स्त्रियाः कृते आगच्छेत् तर्हि किं भविष्यति? तत्र आश्रिता, जैसे मम मित्रं ममोपरि आश्रितम् इति उदाहरण वर्तते। मेरा मित्र मुझ पर आश्रित है, तो मम मित्रं माम आश्रितम्, मम मित्रं माम आश्रितम् इति उदाहरणं भविष्यति। अगर मम भगिनी माम आश्रिता, मम धर्मपत्नी माम आश्रिता, मम अनुजः माम आश्रितः। एवं तत्र आश्रित पदस्य अपि विशेषणं। यथा विशेष्यं भवति, कर्ता भवति,
भविष्यति तथा एव आसीत् पदस्य विस्तृतिः भविष्यति। एवं विचिन्त्यैव अत्र निर्धारणं कृतमस्ति। अतः यथा विशेष्यं यथा कर्ता तथा एव क्रिया एवमेव भविष्यति। इदानीं वयं सर्वेषां पदानां परिचयं स्वीकुर्मः। अद्य इदानीं वयम् एतेषां पदानां व्याख्यां करिष्यामः। व्यूढो रस्कः। इदानीम् एतस्य पदस्य का व्याख्या भविष्यति? व्यूढ विस्तृत, उरः वक्ष। तो व्यूढो रस्कः विस्तृत वक्षाः, विपुल वक्षाः। उरः इत्यस्य कृते वक्ष भवति, छाती, वक्ष वक्ष शब्दः अपि कथं भूतः वर्तते? सकारान्त नपुंसकलिङ्गः वर्तते। अर्थात् वक्षाः एवं वक्तव्यम्। व्यूढो रस्कः विपुल, विस्तृत या विपुल इत्यनयोः पदयोः इत्यनयोः शब्दयोः एकस्य शब्दस्य प्रयोगं कर्तुम् अर्हन्ति भवन्तः। यथा पश्यन्तु, विपुल वक्षाः एवं कथयतु, या फिर कथयतु विस्तृत वक्षाः। वक्षाः, वक्षं यदा वक्षसं कथयति चेत् तर्हि वक्षशब्दः वर्तते, तस्य समासे वक्षाः भवति। वक्षाः जैसे मनाः, समासे एतेषां प्रयोगः भिन्नः भवति। विपुल वक्षाः, वक्षाः इति बहुवचने नास्ति, वक्षाः इति एकवचने वर्तते, समासे भवति। विपुलं वक्षः यस्य, विपुलं वक्षः यस्य इति विपुल वक्षाः एव रूपं भवति। अतः एतस्य व्याख्यां यदा वयं कुर्मः तर्हि विपुल वक्षाः इति भविष्यति, विस्तृत वक्षाः इति भविष्यति। वृषस्कन्धः, वृषभ। तत्र ग्रामीणक्षेत्रे पश्यन्तु, ते कृषकाः भवन्ति, ते स्वकीयानि क्षेत्राणि याभ्यां कर्षन्ति ते भवन्ति वृषभाः। वृषभाः अर्थात् ये कृषकाणां पार्श्वे भवन्ति, क्षेत्राणि कर्षन्ति। कृषकः येन माध्यमेन तत्र क्षेत्रं पृष्ट्वा किं करोति? तत्र अन्नादिकं धान्यादिकम् उत्पादयन्ति। तो तथा एव भवन्ति वृषभाः। वृषः, वृषभ, स्कन्धः, तत्र अंशः। स्कन्धः भवति, पुनश्च तस्य कृते अंशः शब्दः भवति। अंशौ, अंशाः। तो वृषभांशः एवं वक्तुं वयं शक्नुमः। वृषस्कन्धः इत्यस्य व्याख्यायाः कृते वयं वृषभांशः, वृषभ इव अंशौ यस्य वृषभांशः। शालप्रांशुः, शाल इति इत्याख्यः वृक्षः, तो शालवृक्ष प्रांशुः उन्नतः, वृक्षोन्नतः इति व्याख्यां वयम् अत्र करिष्यामः। महाभुजः, महादीर्घ, भुज बाहु, महाबाहुः, तो महाबाहुः। अत्र पश्यन्तु, पुनश्च आत्मकर्मक्षमं देहं, स्वकीयकर्म समर्थं, स्वकीयकर्मणि समर्थं, स्वकीयकर्म समर्थं देहं शरीरम्। आस्थितः प्राप्तः, छात्रः क्षत्रियस्य
छात्रः छात्र इति क्षत्रिय संबंधी छात्रस्य छात्रः इत्यस्य व्याख्या का भविष्यति क्षत्रिय संबंधी धर्मः धर्मः पराक्रमः शौर्यम् इत्यादि गुणाः भवन्ति ते धर्माः भवन्ति ते सः धर्मः भवति तो धर्मः पराक्रमः शौर्यं वा इति इव अत्र अपेयम् और उपमा अर्थवाचकः शब्दः वाचक शब्दः अत्र पश्यन्तु कः दिलीपः दिलीपस्य पदस्य दिलीप इति पदस्य आनयनम् अन्ते वयं करणीयं पुनश्च अस्माभिः करणीयं पुनश्च किम् आसीत् इति क्रियायाः अपि अन्तर्भावः अस्माभिः करणीयः अत्र पश्यन्तु वयं व्याख्यां कृतवन्तः इदानीं वयम् एतस्य कः सरलार्थः इदानीं पश्यामः राजा दिलीपः कथं भूतः आसीत् शुद्धिमत्तरः तु आसीत् इति पूर्वस्मिन् श्लोके उक्तवान् कि सः शुद्धिमत्तरः आसीत् परन्तु तस्य शारीरिक संरचना कीदृशी आसीत् सः कथं लगति स्म सः कथं भूतः लगति स्म तस्य शारीरिक सौन्दर्यं कीदृशम् आसीत् तस्य पराक्रमः कीदृशः आसीत् एवं सर्वं वदति इदानीं पश्यन्तु सः दिलीपस्य उरः वक्षः अतीव विस्तृतम् आसीत् विपुलम् आसीत् तस्य स्कन्धौ वृषभ स्कन्धः इव आस्ताम् सालप्रांशुः सः वृक्षवत् अतीव उन्नतः आसीत् सः तस्य बाहु अतिविशालौ स्तः आस्ताम् तस्य बाहु अतीव विशालौ आस्ताम् तस्य देहः स्वकीयकर्म कर्तुं समर्थः आसीत् अर्थात् सः कदापि कस्यचित् साहाय्यं स्वकर्मणि नैव स्वीकर्तुम् इच्छति स्म अर्थात् तस्य शरीरः तस्य देहः स्वकर्म करणे समर्थः आसीत् तादृशः तस्य देहः आसीत् तस्य देहः स्वकीयकर्म कर्तुं समर्थः आसीत् सः छात्रः धर्मः यथा क्षत्रियस्य धर्मः पराक्रमः भवति पराक्रमे सः छात्रस्य धर्मः इव साक्षात् छात्रस्य पराक्रमः क्षत्रिय संबंधी पराक्रमः सदृशः आसीत् सः दिलीपः तो दिलीपः अतीव दृढः आसीत् तस्य उरः अतीव विपुलं स्कन्धो वृषभः इव सः वृक्षवत् उन्नतः तस्य बाहु अति विशालौ तस्य शरीरं स्वकर्म करणे समर्थः सः क्षत्रिय संबंधी धर्मं पराक्रमं तस्य क्षत्रियानुकूलः पराक्रमः तस्मिन् आसीत् तथा भूतः दिलीपः आसीत् एवम् आशयः इदानीं पश्यन्तु अत्र हिंदी भाषायां कहा था यहाँ पर कालिदास कह रहे हैं कि पहले वाले श्लोक में कहा कि भाई दिलीप नाम के राजा थे और ये भी बताया कि भाई वो तो वंशशूद्र था लेकिन राजा दिलीप भी और भी उससे ज्यादा पवित्रता का पालन करते थे तो और भी पवित्र थे ये आशय बताया गया है। तो अब यहाँ पर इस श्लोक में जो है राजा दिलीप के शारीरिक गठन और
उनके जो है शारीरिक सौंदर्य, शारीरिक गठन, शारीरिक दृढ़ता के विषय में बताया गया है। तो यहाँ पर कह रहे हैं कि राजा दिलीप की जो छाती थी वो बहुत चौड़ी थी, विस्तृत थी। उनके कंधे बैल के समान मजबूत थे, बैल के समान थे। तो जैसे बैल नहीं होता तो बैल के कंधों में रख दिया जाता है जुआ, उसको वो बोलते हैं, ग्रामीण भाषा में जुआ बोलते हैं। और जब किसान जोतने के लिए जाता है तो उनको एक नाद देता है, एक जुआ उसे बोलते हैं, और नाद करके फिर वो उसमें हल लगा करके उनको हाँकता है। तो हल जो है, जमीन, हल का जो फाल होता है लोहे का होता है, नीचे जाता है, और जैसे हाँकता है वैसे ही वो बैल आगे आगे बढ़ते चले जाते हैं, और वो फल जोतता हुआ चला जाता है, पृथ्वी को दो भागों में विभक्त करता हुआ चला जाता है। तो तो जो है उनके कंधे बहुत मजबूत होते हैं, वो ऐसा करते करते बहुत मजबूत हो जाते हैं, क्योंकि जमीन, पक्की जमीन को या फिर थोड़ा जमीन दृढ़ होती है तो उसको जोतना एक बहुत क्षमता चाहिए, बहुत ऊर्जा चाहिए। तो और उसको करते करते वो किसके माध्यम से, जुआ उनके कंधों में रहता है, तो कंधे से वो ताकत लगाते हुए वो आगे की ओर बढ़ते हैं, तो कंधे उनके बहुत मजबूत रहते हैं, इसलिए यहाँ पर उससे तुलना किया। तो और व्यूढ़ इसका देखो, चौड़ी छाती वाली बात बताएं हम, प्रधानमंत्री नरेंद्र मोदी के लिए 56 इंच का जो है सीना, ये कहते हैं। तो चौड़ी छाती का भी एक पहचान होती है कि व्यक्ति बहुत ही मजबूत, बहुत ही शक्तिशाली है। तो वृषस्कंधा, यहाँ पर कंधे की बात बताया कि उनके कंधे बहुत ही मजबूत थे, बैल के समान थे। साल प्रांशु, साल वृक्ष है, लंबा वृक्ष होता है, तो उसके समान वो लंबे थे। एक तो छाती का वर्णन किया, दूसरा ये बता रहे हैं कि वृषस्कंधा, उनके कंधे बहुत मजबूत थे, वृषभ के समान थे। और साल प्रांशु, और वो जो है साल वृक्ष के समान बहुत ऊंचे लंबे थे। महाभुजा, उनकी भुजाएं बहुत बड़ी थी, बड़ी थी, जिनको हम कहते हैं आजान बाहु। आजान बाहु का मतलब जानते हैं, घुटनों से नीचे जिनकी भुजाएं होती हैं उनको आजान बाहु कहते हैं। तो यहाँ पर महाभुजा का आशय है कि जिनकी भुजाएं बहुत लंबी थी, अर्थात दिलीप कैसे थे, तो जिनकी छाती बहुत चौड़ी थी, जिनके कंधे जो है बैल के समान मजबूत थे, जो साल वृक्ष की तरह, वृक्ष की समान बहुत ऊंचे थे, जिनकी भुजाएं बहुत बड़ी थीं, और अपने कर्म को, अपने कार्य को करने में समर्थ देह जिनके पास था, देह से को प्राप्त किए हुए थे, देह जिनके पास था, यानी कि अपने कर्म को समर्थ करने वाले देह से युक्त थे, और क्षत्रिय संबंधी धर्म की तरह थे। अर्थात क्षत्रियों का धर्म क्या है, पराक्रम, शौर्य। तो कहते हैं क्षत्रियों का जो धर्म है उस धर्म पराक्रम की तरह थे, अर्थात साक्षात पराक्रम की मूर्तिमान मूर्ति थी, मूर्तिमान स्वरूप थे, साक्षात पराक्रम की मूर्ति थी, ऐसे वो राजा थे। तो अब यहीं तक आपकी आज की कक्षा, यहाँ पर उपमालंकार का प्रयोग किया गया है, और जो है संभावना भी अभिव्यक्त हो रही है, अपेक्षा है, और यहाँ पर जो है अनुष्टुप छंद का प्रयोग किया गया है। तो आज की कक्षा यहीं तक, फिर कल हम जो है फिर